हरिः ओम श्री गुरुभ्यो नमः. These slokas are recorded by separating the stanza word by word for easy learning. Please share your feedback in the comment. Kindly subscribe and share to others. Om Namo Bhagavate Vasudevaya. Om Namo Narayanaya. श्रीमन्नारायणीयं दशकं 29. उद्गच्छतः तव उद्गच्छतः तव उद्गच्छतस्तव उद्गच्छतस्तव करात् अमृतं हरत्सु करात् अमृतं हरत्सु करादमृतं हरत्सु करादमृतं हरत्सु उद्गच्छतस्तव करादमृतं हरत्सु उद्गच्छतस्तव करादमृतं हरत्सु दैत्येषु दैत्येषु तान् अशरणान् अनुनीय देवान् तान् अशरणाननुनीय देवान् उद्गच्छतस्तव करदामृतं हरत्सु दैत्येषु तान् अशरणाननुनीय देवान् उद्गच्छतस्तव करादमृतं हरत्सु दैत्येषु तान् अशरणाननुनीय देवान् सद्यः तिरोदधित देव भवत्प्रभावात् सद्यस्तिरोदधित देव भवत्प्रभावात् सद्यस्तिरोदधित देव भवत्प्रभावात् उद्यत् स्वयूथ्यकलः दितिजा बभूवुः उद्यत्स्वयूथ्यकलः दितिजा बभूवुः उद्यत्स्वयूथ्यकलः दितिजा बभूवुः सद्यस्तिरोदधित देव भवत्प्रभावात् उद्यत्स्वयूथ्यकलः दितिजा बभूवुः सद्यस्तिरोदधित देव भवत्प्रभावात् उद्यत्स्वयूथ्यकलः दितिजा बभूवुः उद्गच्छतस्तव करादमृतं हरत्सु दैत्येषु तान् शरणाननुनीय देवान् सद्यस्तिरोदधित देव भवत्प्रभावात् उद्यत्स्वयूथ्यकलः दितिजा बभूवुः उद्गच्छतस्तव करादमृतं हरत्सु दैत्येषु तान् शरणाननुनीय देवान् सद्यस्तिरोदधित देव भवत्प्रभावात् उद्यत्स्वयूथ्यकलः दितिजा बभूवुः उद्गच्छतस्तव करादमृतं हरत्सु दैत्येषु तान् शरणाननुनीय देवान् सद्यस्तिरोदधित देव भवत्प्रभावात् उद्यत्स्वयूथ्यकलः दितिजा बभूवुः उद्गच्छतस्तव करादमृतं हरत्सु दैत्येषु तान् शरणाननुनीय देवान् सद्यस्तिरोदधित देव भवत्प्रभावात् उद्यत्स्वयूथ्यकलः दितिजा बभूवुः।